अथ ऋग्वेदे षष्ठाष्टके सप्तमोऽध्यायः। ॐ इन्द्राय सामगाय तविप्राय बृहते बृहत् कर्मकृते विपश्चिते पनस्य वे त्वमिन्द्राभिभूरसि त्वं सूर्यमरोचयः विश्वकर्मा विश्वदेवो महाङ्गसि विभ्राजन् ज्योतिषा स्वा अरगच्छोरोचनम् दिवः देवास्त इन्द्रसख्याय जेमिरे इन्द्रनो गतिप्रियः सत्राजितगोः ह्यः गिरिर्न विश्वदस्पृथुः पतिर्दिवः अभिः सद्य सोमपा उभे बभूथरोदसी इन्द्रासि सुन्वतो वृथः पतिर्दिवः त्वम् हि शश्वतीनामिन्द्रदर्ता पुरामसि हन्तादस्योर्मनोर्वृतः पतिर्दिवः अथा हे इन्द्रगिर्वण उपत्वा कामान्महः ससृज्महे उदेवयन्त उदभिः वार्णत्वा आयव्याभिर्वर्धन्ति शूरब्रह्माणि मा वृद्ध्वाम् सञ्जिगद्रिवो दिवे दिवे युञ्जन्ति हरेः शिरस्य गाथयोरौ रथ उरुयुगे इन्द्रवाहावचो युजाः त्वन्न इन्द्राभरङ्गोजो नृम्णम् शतक्रतो विचर्षणे आवीरम् प्रतनाशहम् त्वम् हि नः पिता वसोत्तम् माता शतक्रतो बभूविथ अथा ते सुन्नमीमहे त्वाम् शुष्मिन् पुरुहूतवाजयन्तमुपब्रुवे शतक्रतो स नो रास्वसुवीर्यम् त्वामिदाह्यो नरोऽपीप्यन्वज्रिन्भूर्णयः स इन्द्रस्तोमवाहसामिह श्रुत्युपस्वसरमागहि मत्स्वासु शिप्रहरिभस्तदेमहे त्वे आभूषन्ति वेधसाः तव श्रवांस्युपमान्युख्याः सुतेष्विन्द्रगिर्वणः श्रायन्त इव सूर्यम् विश्वेदिन्द्रस्य भक्षत वसो निजाते जनमान ओजसा प्रतिभागन्नदेधिम अनर्षरातिम् वसुदामुपस्तु हि भद्रा इन्द्रस्य रातयाः सो अस्य कामम् विधतो नरोषति मनो दानाय चोदयन् त्वमिन्द्रप्रतोर्तिष्वभिविश्वाः असि स्पृधाः अशस्तिहा जनिता विश्वतोरसि त्वन्तोर्यतरुष्यतः अनुते शुष्मन्तुरयन्तमीयतोः क्षोणीशिशुन्नमातराः विश्वास्ते स्पृधश्नतयन्तमन्यवे वृत्रम् यदिन्द्रतोर्वसि इत ऊतीवो अजरम् प्रहेतारमप्रहितम् आशुञ्जेताहारम् हेताहारम् रथेतममदोर्तम् तु क्रियावृतम् निष्कर्तारमनिष्कृतम् सहस्कृतम् शतमोदिम् शतक्रतुम् समानमिन्द्रमवसे हवामहे वसवानम् वसूजुवम् अयन्त एवि तन्वा पुरस्ताद्विश्वे देवा अभिमायन्ति पश्चात् यदा मह्यन्दीधरो भागमिन्द्रादिन्मया कृणवो वीर्याणि तथा आमिते मधुनो भक्षमग्रे हितस्ते भागः सुतो अस्तु सोमाः असश्चत्वम् दक्षिणतः सखा मेधा वृत्राणि जङ्घना बभूरि प्रसुस्तोमम् भरतवाजयन्त इन्द्राय सत्यम् यदि सत्यमस्ति नेन्द्रो अस्ति दिनेम उत आहक इन्द्रदर्शकमभिष्टवाम अयमस्मि जरितः पश्य मेह विश्वा जातान्यभ्यस्ति मह्ना ऋतस्य मा प्रदिशो वर्धयन्त्यादर्दिरो भुवनादर्दरीमि आयन्ना आवेना अरुहन् ऋतस्यङ्गेकमासेनम् हर्यतस्य पृष्ठे मनश्चिन्मे हृद आप्रत्यवोचदधिकृतञ्छिषुमन्तः सखायः विश्वेत्ताते सवनेषु प्रवाच्याया चकर्थमघवन्निन्द्रसुन्वते आरावतम् यत्पुरुसंहृतम् वस्वपावृणोः शरभाय ऋषिबन्धवे प्रणोनन्धावता पृथङ्नेहयोगो अवापरीत ऋषेम् वृत्रस्य पर्मणि वज्रमिन्द्रो अपीपतत् मनोजवा अयमान आयसे मदरत्पुरम् इवं सुपर्णो गत्ताय सोमं वज्रिण आभरत्
समुद्रे अन्तःशयत उद्दावज्रो अभिवृतः परन्त्यस्मै संयतः पुरः प्रस्रवणा बलिम् यद्वाग्वदन्त्यविजेतनानि राष्ट्रे देवानान्निषसादमन्द्रा चतस्रवूर्जन् दुदुहे पयांसि क्वस्मिदस्याः परमम् जगाम देवीम् वाचमजनयन्त देवास्ताम् विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन् दुहानाधेनुर्वागस्मानुपसुस्तुतैतो सखे विष्णोवितरम् विक्रमस्वद्यौर्देहि लोकम् वज्राय विष्कभे अनाववृत्रम् ऋणजावसिन्धो निन्द्रस्य यन्तु प्रसवे विसृष्टाः पृथगित्था समर्त्यश्च शवे देवतातये यो नूनम् मित्रावरुणावभिष्टय आचक्रे हव्यदातये परिशिष्ठक्षत्रा उरुचक्षसा नरा राजानादीर्घश्रुत्तमा ता बाहुतानदंसनारथर्यतः साकम् सूर्यस्य रश्मिभिः प्रयो वाम् मित्रावरुणाजिरो दूतो अद्रवत् अयः शीर्षामदे रघुः नयः सम्पृच्छेन पुनर्हवेतवेन संवादाय रमते तस्मान्नो अद्य समृतेरुष्यतम् बाहुभ्यान्न पुरुष्यतम् प्रमित्राय प्रार्यम्णे स चथ्यमृतावसो वरोध्या अम्बरुणे छन्द्यम्बजस्तोत्रम् राजसुगायत तेहिन्विरे अरुणञ्जेन्यम्बस्वेकम् पुत्रम् दिसॄणाम् ते धामान्यवृतामर्त्याः नामदब्धा अभिचक्षते आमेव जांस्युज्यताद्युमत्तमानि कर्ताः उभायाः तन्ना सत्या सजोषसा प्रतिहव्यानि भीतये रादीयद्वामरक्षसंहवामहे युवाभ्याम् वाजिनीवसु प्राचीन्होत्राम् प्रतिरन्तावितन्नरा गृणानाजमदग्निना आनो यज्ञन्ति विस्पृशम् वायो याहि सुमन्मभिः अन्तः पवित्रमुपरिश्रेणानो ओयम् शुक्रो अयामि ते वेद्यद्धर्युः पथिभेरजिष्ठैः प्रतिहव्यानि भीतये अथानियुद्ध उभयस्य नः पिबशुचिम् सोमङ्गवाशिनम् पण्महाम् असि सूर्यबलादित्यमहाम् असि महस्ते सतो महिमापनस्य तेऽर्थादेव महाम् असि वट्सूर्यश्रवसा महाम् असि सत्रादेव महाम् असि वह्ना देवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यम् इयय्यानेत्यर्किणे रूपारोहिण्या कृता चित्रेव प्रत्यदर्श्या यद्या अन्तर्दशसु बाहुषु प्रजाः तिस्रो अत्यायमेयुर्न्या अन्या अर्कमभितो विविश्रे बृहद्धतस्थौ भुवनेष्वन्तः पवमानो हरितः विवेश माता रुद्राणाम् दुहिता वसूनाम् स्वसादित्यानामृतस्य नाभिः प्रणुवो चञ्जिगितुषे जनायमागामनागामदितिम् वधिष्ठ वचोभितम् वाचमुदीरयन्तीम् विश्वाभिर्ध्येभिरुपतिष्ठमानाम् देवीम् देवेभ्यः पर्येयुषीम् गामावृक्तमर्त्यो दभ्रजेताः त्वमग्ने बृहद्वजो दधासि देवदाशुषे कविर्गृहपतिर्युवा स न ईडानया सह देवाम् अग्ने दुमस्युवा चिकिद्विभानवावः वयाहस्विद्युजा भयम् ज्योतिष्ठेन यविष्ठ्य अभिष्मो वाजसादये और्वभृगुवच्छुजिमप्नवानवदाहुवे अग्निम् समुद्रवाससम् उवे वातस्वनम् कविम् पर्जन्यक्रन्द्यम् सहाः अग्निम् समुद्रवाससम् आसवम् सवितुर्यथा भगस्येव भुजिम् हुवे अग्निम् समुद्रवाससम् अग्निम् वो वृथन्तमध्वराणाम् पुरोतमम् अच्छानप्त्रे सहस्वते अयम् यथा न आपुवद्वष्टा रूपेव दक्ष्याः अस्य क्रत्वा यशस्वतः अयम् विश्वा अभिश्रियोद्यर्देवेषु वद्यते आवाजैरुपनोगमत् विश्वेषामिह स्तु हि होतॄणाम् यशस्तमम्
अग्नियज्ञेषु पूर्व्यम् क्षीरम् पावकशोजिषम् ज्येष्ठो योदमेष्वा ईदाय दीर्घश्रुत्तमः तमर्वन्तन्नसा न सिङ्गृणीः विप्रशुष्मिणम् पित्रन्नयातयज्जनम् उपत्वा जामयोगिरोदेति शदीर्घविष्कृताः वायोरणीके अस्थिरन् यस्य त्रिधात्ववृतम् बर्हिस्तस्थावसन्दिनम् आपश्चिन्निरदापदम् पदम् देवस्य मीळ्हुषो नादृष्टाभिरोतिभिः भद्रासूर्य इवोपदृक् अग्ने कृतस्य धीतिभिस्ते पानो देव शोचिषाः आदेवान् वक्षि यक्षि च तन्त्वा जनन्तमातरः कविन्देवासो अङ्गिरः हव्यवाहममर्त्यम् प्रचेतसन्ता कवेऽग्ने दूतम् वरेण्यम् हव्यवाहन्निषेदिरे न हि मे अस्य ज्ञानस्वतिर्वनन्वति अथैतादृग्भरामि ते यदग्ने कानि कानि खिलाते दारोणि दद्मसे ताजुषस्वजविष्ठ्या यदत्युपजिह्विकायत्वम्रो अतिसर्पति सर्वम् तदस्तु ते कृतम् अग्निमिन्धा नो मनसाधियम् सचेतमर्त्याः अग्निमेधे विवस्वभिः अदर्शिगातु वित्तमो यस्मिन् प्रदान्याः दधुः उपोषु जातमार्यस्य वर्धनमग्निन्नक्षन्तनो गिराः प्रदैवो दासो अग्निर्देवाम् गच्छानवज्मनाः अनुमातरम् पृथिवीम् विवावृते तस्थौ नाकस्य सानवि यस्माद्रेजन्तकृष्टयश्चरकृत्यानि कृण्वतः सहस्रसाम् मेधसा ताविपद्मनाग्निन्धेभिः सपर्यत प्रयम् राजे निनेशसि मर्तो यस्ते वसोदाशत् स वीरम् दत्ते अग्न उक्थशंसिनन्त्मना सहस्रपोषिणम् स दृढे चिदभिर्णद्दिवाजमर्वता स धत्ते अक्षितिश्रवाः ते देवत्रा सदा पुरोवसो विश्वा वामानि धीमहि यो विश्वादयते वसुहोता मन्द्रो जनानाम् मधोर्नपात्रा प्रथमान्यस्मै प्रस्तोमायन्त्यग्नये अश्वन्नगीर्भिरथ्यम् सुदानवोमनुमृज्यन्ते देवयवाः उभे तोकेतनयेदस्म विश्पते परशिराधो मघोनाः प्रमम् निष्ठाय गायतर्ताव्ने बृहते शुक्रशोचिषे उपस्तुतासो अग्नये आवंसते मघवा वीरमद्यशः समिद्धोऽद्युम्न्याहुतः कुविन्नो अस्य सुमतिर्नते यस्यच्छावादेभिरागमद् श्रेष्ठमुप्रियाणाम् स्तुह्याः सावातिथिम् अग्निम् रथानाय्यमम् उदितायो निदिता वेदिता वस्वायज्ञियो भवर्तते दुष्टरायस्य प्रवणेनोर्मयो धियावाजंसिषा आसतः मानो हृणीतामतिथिर्वसुरग्निः पुरप्रशस्त एषः यः सुहोतास्त्वद्वरः मोदेरिषन्ये अच्छोक्तिभिर्वसोऽग्ने केभिश्चिदेवैः कीरिश्चिद्धित्वा मीट्टे दूत्याय रातौ यस्वध्वरः आग्नेयाहि मरुत्सखा रुद्रेभिः सोमपीतये सोभर्या उपसुष्टुतिम् आदयस्वस्वर्णरे स्वादिष्ठया मदिष्ठया विश्वेश्वरविरूपाक्ष विश्वरूप सदाशिव शरणम् भवभूतेश करुणाकर शङ्कर हर शम्भो महादेव विश्वेशामरवल्लभ शिव शङ्कर सर्वात्मन्नीलकण्ठ नमोऽस्तु ते मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय सर्वाय महादेवाय ते नमः उग्रायोग्राकनाशाय भीमाय भयहारिणे ईशानाय नमस्तुभ्यम् पशूनाम् पतये नमः दशसप्तजनामानि मण्डलान्तेषु यः पठेत् स शिवस्य पदम् गत्वा शिवलोके महीयते नास्ति मृत्युभयम् तस्य पापरोगादि किञ्चन यज्ञेशाच्युत गोविन्द माधवानन्द केशव कृष्ण विष्णो ऋषिकेश वासुदेव नमोऽस्तु ते कृष्णाय गोपीनाथाय चक्रिणे मुदवैरिणे
रुक्मिणीशाय गोपाय गोविन्दाय नमो नमः साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः हरिहर शिव शङ्कर वामन वासुदेव विरामस्तावतु विश्वेश्वराय नमः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ स्वादिष्ठया मदिष्ठया पवस्वसो मधारया इन्द्राय पातवे सुतः रक्षोः विश्वजर्षणिरभियो निमयो हतम् तृणासधस्थमासदत् परिबोधातमो भवमङ्गिष्ठो रुद्रहन्तमः पर्षिराधो मघोनाम् अभ्यर्षमहानाम् देवानाम् भीतिमन्धसा अभिवाजमुतश्रवाः त्वामच्छाचरामसि तदिदर्थम् दिवे दिवे इन्दोद्वेन आशसाः पुनातिते परिसृतम् सोमम् सूर्यस्य दुहिता वारेण शश्वतातना तमीमन्वे समर्य आगृह्णन्ति योषणो दश स्वसारः पार्ये दिवे तमीम् हिन्वन्त्यग्रुबोधमन्ति बाकुरन्धृतिम् त्रिधातु वारणम् मधु अभीममघ्नाः उत श्रीणन्ति धेन पश्यिषुम् सोममिन्द्राय पातवे अस्येदिन्द्रो मदेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघाचमम् हते पवस्पदे पवीरति पवित्रम् सोमरम् ह्याः इन्द्रमिन्दो वृषाभिष आवज्यस्वमहिप्सरो वृषेन्दोर्जुम्नवत्तमः आयोनिन्धर्णसिः सदः अधुक्षतप्रियम् मधुधारासुतस्य वेधसाः अपोपशिष्टसुक्रतोः महान्तम् रामहीरन्वापो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे समुद्रो अप्सुमामृते विष्टम्भो धरुणो दिवः सोमः पवित्रे अस्मयोः अजिक्रददृशा हरिर्महान्मित्रो न दर्शतः संसूर्येण रोचसे गिरस्त इन्दहोजसामनुमृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भसे तन्त्वामदाय कृष्पय उलोककृत्नुमीमहे तव प्रशस्तयो महीः अस्मभ्यमिन्दविन्द्रयुर्मत्तः पवस्वधारया पर्जन्यो वृष्टिमाम् इव कोशा इन्दो नृषा अस्य श्वसा वाजसा उत आत्मा यज्ञस्य पूर्व्यः एष देवो अमर्त्यः पर्णवेरिपदीयते अभिद्रोणान्यासदम् एष देवो विपाकृतो जिह्वरांसि धावति पवमानो अदाभ्यः एष देवो विपन्युभिः पवमानरतायुभिः हरिर्वाजाय मृज्यते एष विश्वानिवार्याशूरो यन्निवसत्वभिः पवमानस्य शासति एष देवो रथर्यति पवमानो दशस्यति आविष्कृणोति वग्वनुम् एष विप्रैरभिष्टुतोपो देवो विगाहते दधद्रत्नानि दाशुषे एष दिवम् विधावति तिरोरजांसि धारया पवमानः कनिक्रदत् एष दिवम् व्यासरत्तिरोरजांस्य स्मृतः पवमानस्वध्वरः एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिः पवित्रे अर्षति एष पुस्य पुरव्रतो जज्ञानो जनयन्निषाः धारया पवते सुतः सनाचसो मजेषि च पवमानमहिश्रवाः अथा नोवस्य संस्कृति सनाज्योतिः सनास्वा अर्विश्वाचसो मसौभगा अथा नोवस्य संस्कृति सनादक्षमुदक्रतुमपसोममृतो जहि अथा नोवस्य संस्कृति पवेतारः पुनीतन सोममिन्द्राय पातवे अथा नोवस्य संस्कृति त्वम् सूर्येण आपयत वक्रत्वातबोधिभिः अथा नोवस्य संस्कृति तवक्रत्वातबोधिभिर्जोक्पश्येम सूर्यम् अथा नोवस्य संस्कृति अभ्यर्षस्वायुध सोमद्विबर्हसं रयिम् अथा नोवस्य संस्कृति
अभ्या अर्षानपच्युतो रजिम् समत्सु सासहि अथा नो वस्य संस्कृति त्वा यज्ञैरवेवृथन् पवमानविधर्मणि अथा नो वस्य संस्कृति प्रयन्नश्चित्रमश्विनमिन्दो विश्वायुमाभर अथा नो वस्य संस्कृति समिद्धो विश्वतस्पतिः पवमानो विराजते प्रीणन् वृषाकनिक्रदत् तनो नभात्पवमानः शृङ्गे शिशानो अर्षति अन्तरिक्षेण रारजत् ईळेऽन्यः पवमानो रयिर्विराजति द्युमान् पथोर्धाराभिरोजसा बर्हिः प्राचीनमोजसा पवमानस्तृणन् हरेः देवेषु देव ईयते उदातैर्जिहते बृहद्वारो देवीर्हिरण्ययैः पवमानेन सुष्टुताः सुशिल्पे बृहति मही पवमानो वृषण्यति नक्तोषासा न दर्शते उभा देवा नृचक्षसा होता रादैव्याहुवे पवमान इन्द्रो वृषाः भारते पवमानस्य सरस्वतीडा मही इमन्नो यज्ञमागमन्तिस्रो देवी सुपेशसः त्वष्टारमग्रजान् गोपाम्बुरो यावानमाहुवे इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः वनस्पतिम् पवमानमध्वा समङ्घिधारया सहस्रवर्षम् हरितम् भ्राजमानम् हिरण्ययम् विश्वे देवा स्वाहा कृतिम् पवमानस्यागत वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषसः मन्द्रया सोमधारया वृषा पवस्पते पयुः अव्यो वारेष्वस्मयुः अभिद्यम् मद्यम् मदमिन्द्रमिन्द्र इति क्षर अभिवाजिनो अर्वतः अभिद्यम् पूर्व्यम् मदम् सुबानो अर्षपवित्रः अभिवाजमुतश्रवाः अनुद्रप्सास इन्दव आपो न प्रवतासरन् पुराना इन्द्रमाशत यमत्यमिव वाजिनम् मृजन्ति योषणो दश वने क्रीडन्तमत्यमिम् तङ्गोभिर्वृषणम् रसम्मदाय देववेतये सुतम्भराय संसृज देवो देवाय धारयेन्द्राय भवते सुतः पयो यदस्य पीपयत् आत्मा यज्ञस्य रंह्यासुष्वाणः पवते सुतः रत्नन्निपातिकाव्यम् देवा पुनान इन्द्रयुर्मदम् अधिष्ठभीतये गुहाजिद्ददिशे गिराः असृग्रमिन्दवः पथा धर्मन् ऋतस्य सुश्रियाः विदाना अस्य योजनम् प्रधारामध्वो अग्र्यो महीरपो विगाहते हविर्हविष्वन्द्याः प्रयुजो वाचो अग्र्यो वृषावचक्रदद्वने सद्माभिसत्यो अध्वरः पर्यत्काव्याः कविर्नृम्णावसानो अर्षति स्वर्वाजेसि शासति पवमानो अभिस्पृतो विशो राजेव सीदति यदि मृण्वन्ति वेधसाः अव्यो वारे परिप्रियो हरिर्वनेषु सीदति देवो वनुष्यते मती स वायुमिन्द्रमश्विना साकम् मदेन गच्छति रणायो अस्य धर्मभिः आमित्रावरुणावगम् मध्वः पवन्त ऊर्मयाः विदाना अस्य शक्मभिः अस्मभ्यम् रोदसे रजिम् मध्वो वाजस्य सातये श्रवो वसूनि सञ्जितम् एते सोमाः अभिप्रियमिन्द्रस्य काममक्षरन् वर्धन्तो अस्य वीर्यम् पुराणासश्च मूषतो गच्छन्तो वायुमश्विनाः तेनोधान्तु सुवीर्यम् इन्द्रस्य सोमरातसे पुराणो हार्दिचोदय ऋतस्य योनिमासदम् वृजन्ति द्वादशक्षिपो हिन्वन्ति सप्तधीतयाः अनुविप्रा अमादिशुः देवेभ्यः स्वामदायकम् सृजानमतिमेष्याः सङ्गोभिर्वासयामसि पुराणः कलशेष्वावस्त्राण्यरुषो हरिः परिगव्यान्यव्यत मखो न आपवस्वनो जहि विश्वा अपद्विषाः इन्दो सखायमाविश वृष्टिन्दिवः परिस्रवद्युम्नम् पृथिव्या अति सहो नः सोमवृत्सुधाः
ऋचक्षसन्त्वा वयमिन्द्रपीतम् स्वर्विदम् भक्ष्येमहि प्रजामिषम् परिप्रियादिवः कविर्वयांसि नप्त्योरहितः सुवानो याति कविक्रतुः प्रप्रक्षयाय पन्यसे जनाय जुष्टो अद्रुहे वीर्यर्षतनिष्ठया स सोनुर्मातरा शुचिर्जातो जाते अरोचयत् महान्महेरता वृथा स सप्तधीतिभिर्हितो नद्यो अजिन्मदद्रुहाः या एकमक्षिवा वृथुः ता अभिसन्दमस्कृतम् महेयुवा नमादधुः इन्दुमिन्द्रतवौ व्रते अभिवह्निरमर्त्यः सप्त पश्यति वा बहिः कृविर्देवीरतर्पयत् अवाकल्पेषु नः पुमस्तमांसि सोमयोध्या तानि पुनानजङ्घनः नूनं यसेन वीयसे सूक्ताय साधया पथः रत्नभद्रोचया रुचाः पवमानमहिश्रभोगामश्वम् राशिवीरवत् सना मेधां सना स्वाहा प्रस्वानासोरथा इवार्वन्तो न श्रवस्य वाः सोमासोराये अक्रमुः हिन्वानासोरथा इव दधन्विरेगभस्त्योः भरासः कारिणामिव राजानो न प्रशस्तिभिः सोमासो गोभिरञ्जते यज्ञो न सप्तधातृभिः परिशुभानास इन्दवो मदाय बर्हणा गिरा सुता अर्षन्ति धारया आपानासो विवस्वतो जनन्त उषसो भगम् सूरा अण्वम् विलम्बते अपद्वारामतीनाम् रत्नार्ण्वन्ति कारवाः कृष्णो हरस आयवाः समीचीनास आसते होतारः सप्तजामयः पदमेकस्य विप्रतः नाभानाभिन्नादते चक्षुश्चित्सूर्ये सजा अवेरपत्यपादुहे अभिप्रियादिवस्पदमद्धर्युभिर्गुहाहितम् सूरः पश्यति चक्षसा उपास्मै गायता नरः पवमानायेन्दवे अभिदेवाम् वियक्षते अभिते मधुनापयोधर्बाणो अशिश्रयोः देवम् देवाय देवयो स नः पवस्वशङ्गवे सञ्जनाय समर्वते शम्राजन्नोषधीभ्यः बभ्रवेणुस्वतमसे रुडाय दिविस्पृशे सोमाय गाथमर्चत हस्तच्युतेभिरद्रिभिः सुतम् सोमम् पुनीतन मधाबाधावता मधु नमसेदुपसेदललग्नेदभिश्रेणीतन इन्दुमिन्द्रे दधातन अमित्रः विचर्षणिः पवस्वसोमशङ्गवे देवेभ्यो अनुकामकृत इन्द्राय सोमपातवे मदाय परिषिच्यसे मनश्चिन्मनसस्पतिः पवमानसुवीर्यम् रयिम् सोमरिरीहिणः इन्दविन्द्रेण नो युजा सोमासग्रमिन्दवः सुता ऋतस्य सादने इन्द्राय मधुमत्तमाः अभिविप्रा अनूषतगावो वत्सन्नमातराः इन्द्रम् सोमस्य पीतये मदच्युत्क्षेति सादने सिन्धोरोर्माविपश्चित् सोमो गौरी अधिश्रितः दिवो नाभाविचक्षणो व्योपारे महीयते सोमो यः सुक्रतुः कविः यः सोमः कलशेष्वा अन्तः पवित्राहितः कमिन्दुः परिषस्वते प्रवाचमिन्दुरिष्यति समुद्रस्यादिविष्टपे जिन्वन् कोशम् मधुश्च्युतम् इत्यस्तोत्रो वनस्पतिर्धेनामन्दः सपर्दुखाः हिन्वानो मानुषायुगा अभिप्रियादिवस्पदा सोमो हिन्वानो अर्षति विप्रस्य धारया कविः आपवमानधारय रयिम् सहस्रवर्चसम् अस्मे इन्द्रो स्वाभुवम् इति षष्ठाष्टके सप्तमोऽध्यायः।